गणानां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सेवसादनम् श्रीमहादये नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयोजने वधन्वानि धन्वसि तेषां सहस्रयोजने वधन्वानि धन्वसि तेषां सहस्रयोजने वधन्वानि धन्वसि तेषां सहस्रयोजने वधन्वानि तन्मसि तेषां सहस्रयोजने वधन्वानि तन्मसि तेषां सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्दरिक्षे भवाधि अस्मिन् महत्यर्णवेन्दरिक्षे भवाधि अस्मिन् महत्यर्णवेन्दरिक्षे भवाधि नीलग्रीवाशितिकण्ठाः सर्वा अतः क्षमाचराः नीलग्रीवाशितिकण्ठाः सर्वा अतः क्षमाचराः नीलग्रीवाशितिकण्ठाः सर्वा अतः क्षमाचराः नीलग्रीवाशितिकण्ठा इवघं रुद्रा उपसृताः नीलग्रीवाशितिकण्ठादिवगं रुद्रा उपश्रिताः नीलग्रीवाशितिकण्ठादिवगं रुद्रा उपश्रिताः ये वृक्षेषु तस्मिन् धरा नीलग्रीवा विलोहिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्तभक्तिनः ये भूतानामधिपतयो विशिखासक्तभक्तिनः ये भूतानामधिपतयो विशिखासक्तभक्तिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पदां पतिरक्षय इलवृतायव्युतः ये पदां पतिरक्षय ऐलवृतायव्युतः ये पदां पतिरक्षय ऐलवृतायव्युतः ये तीर्थानि प्रचरन्ति सुधावन्तो निसङ्घिनः ये तीर्थानि प्रचरन्ति स्मृतावन्तो निषङ्गिणः ये तीर्थानि प्रचरन्ति स्मृतावन्तो निषङ्गिणः य एतावन्दस्य भूयागुंसस्य दिशो रुद्धावितस्तिरे य एतावन्दस्य भूयागुंसश्च दिशो रुद्रावितस्तिरे य एतावन्दस्य भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि तेषां सहस्रयोजने वदन्वानि तन्मसि तेषां सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् नमो रुद्रेभ्यो ये पृथिव्याम् नमो रुद्रेभ्यो
येषामन्यं वादः येऽन्तरिक्षे ये दिवि येषामन्नं वादः येऽन्तरिक्षे ये दिवि येषामन्नं वादः वर्षमिषवस्तेभ्यो दश प्राचीः वर्षमिषवस्तेभ्यो दश प्राचीः वर्षमिषवस्तेभ्यो दश प्राचीः दश दक्षिणा दश प्रदीधिर्दशोधीः दश दक्षिणा दश प्रदीधिर्दशोदीः दश दक्षिणा दश प्रदीधिर्दशोदीः दशोर्ध्वास्तेभ्यो नमः दशोर्ध्वास्तेभ्यो नमः दशोर्ध्वास्तेभ्यो नमः तेनो मृडयन्तु तेयं धिष्मो यच्च नो द्वेष्टि तेनो मृडयन्तु तेयं धिष्मो यश्च नो द्वेष्टि तेनो मृडयन्तु तेयं धिष्मो यश्च नो द्वेष्टि तं वोजम्भे ददामि तं भोजम्भे ददामि तं भोजम्भे ददामि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नं वादो वर्षमिषवः नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नं वादो वर्षमिषवः नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नं वादो वर्षमिषवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदीधिर्दशोदीधिर्दशोर्ध्वा तेभ्यो नमः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदीधिर्दशोदीधिर्दशोर्ध्वास्तेभ्यो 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 नमः तेनो मृडयन्तु तेयं धिष्मो यच्च नो द्वेष्टि तं भोजम्भे ददामि तेनो मृडयन्तु तेयं धिष्मो यश्च नो द्वेष्टि तं भोजम्भे ददामि तेनो मृडयन्तु तेयं धिष्मो यश्च नो द्वेष्टि तं भोजम्भे ददामि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नं वादो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदीधिर्दशोदीधिर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं धिष्मो यश्च नो द्वेष्टि तं भोजम्भे ददामि ॐ शान्ति शान्ति शान्तिः सहस्राणि सहस्रशो ये रुद्रा अभिभूम्या येषां सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेन्द्ररिक्षे भवानि दीनग्रीवाः शितिकण्ठाः सर्वाधाश्रमाचराः दीनग्रीवाः शितिकण्ठादिवगं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्चरा नीलग्रीवा विलोहितः ये भूतानामधिपतयो विशिखासक्तवर्तिनः ये अन्येषु विविध्यं विपात्रेषु विपदो जनाय
प्रचरन्ति श्रावन्तोनिषज्ञिनः यदेदानन्दश्च भूयानन्दश्च दिशो रुद्राभिरस्तिने तेषां सहस्रयोजने वधन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं मातो वर्षमिषभस्तेभ्यो दश प्रागे दश दक्षिणा दश प्रदीजे दशोदीजे नमस्ते नामृतयं तुतेयं भीष्मो यच्च नोद्धेष्टितं भोजं मे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मुक्षीयमामृतात् उर्वारुकमिव वन्दनात् मृत्योर्मुक्षीयमामृतात् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नव्यो अप्सुय ओषधीषु यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो अग्नौ यो अप्सुय ओषधीषु रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु रुद्रो अग्नव्यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषु सुधन्वा तमुष्टु हि यस्विषु सुधन्वा तमुष्टु हि यस्विषु सुधन्वा यो विश्वस्य क्षयति भेषजस्य यो विश्वस्य क्षयति भेषजस्य यो विश्वस्य क्षयति भेषजस्य तमुष्टु हि यस्विषु सुधन्वा यो विश्वस्य क्षयति भेषजस्य तमुष्टि यस्विषु सुधन्वा यो विश्वस्य क्षयति भेषजस्य तमुष्टु यस्विषु सुधन्वा यो विश्वस्य क्षयति भेषजस्य क्षयति भेषजस्य क्षयति भेषजस्य तमुष्टु यस्या मेरे भेषजस्य तमुष्टु यस्विषु सुधन्वा यो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशो मनसाय रुद्रम् यक्ष्वामहेशो मनसाय रुद्रम् यक्ष्वामहेशो मनसाय रुद्रम् नमो बिर्देवमसुदन्दुवस्य नमो बिर्देवमसुदन्दुवस्य नमो बिर्देवमसुदन्दुवस्य यक्ष्वामहेशो मनसाय रुद्रम् नमो बिर्देवमसुदन्दुवस्य यक्ष्वामहेशो मनसाय रुद्रम् नमो बिर्देवमसुदन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशोऽयगं शिवाभिवर्षणः अयं मे विश्ववेशोऽयगं शिवाभिवर्षणः अयं मे विश्ववेशोऽयगं शिवाभिवर्षणः सहस्रमयुतं वासा मृत्यो मृत्याय हन्तवे एते सहस्रमयुतं वासा मृत्यो मर्त्याय हन्तवे एते सहस्रमयुतं वासा मृत्यो मर्त्याय हन्तवे यज्ञस्य मायया सर्वान् वयजामहे यज्ञस्य मायया सर्वान् वयजामहे तान् यज्ञस्य मायया सर्वान् वयजामहे
मृत्यवे स्वाहा मृत्यवे स्वाहा मृत्यवे स्वाहा मृत्यवे स्वाहा मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां घ्रन्दिरसि रुद्रो मा विशान्तकः प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः येनान्नेन आप्यायस्व तेनान्नेन आप्यायस्व तेनान्नेन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवों शान्तिः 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 सदाशिवों शान्तिः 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 सदाशिवों शान्तिः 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 त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्भक्षेयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रा विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टुभिरस्विषस्सु धन्वायो विश्वस्य क्षयनिवेशजस्य यक्ष्वामहे सौतो मनसाय रुद्रं नमोऽभिर्देवासर्वस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिवर्षणः ये ते सहस्रमयुतं वाचा मृत्यो मत्याय हन्तवे तान्यज्ञस्य मायया सर्वानवयजामहे मृत्यकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ